दशकम 4 ग्रुप 1 टोकन नंबर 4 दशकम 4 गं गणपते नमः गं सरस्वते नमः गं गुरुभ्यो नमः गं वेदव्यासाय नमः गं दक्षिणामूर्ते नमः श्री गुरुवायूरप्पा प्रसीद प्रसीद श्रीमन्नारायणीयं दशकं 4 अष्टाङ्गयोगं तत्सिद्धि प्रकारము कल्यतामपुरुष्वतावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिवीर्यमयी प्राप्तवादिनियमैश्च पाविताः कूर्महे दृढममी सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्दरनुचिन्त्य सन्ददं प्राणवायुमपि यम्य निर्मलाः इन्द्रियाणि विषयाददापः त्यास्महे भवदुपासनोन्मुखाः अस्फुटेव कुशिते प्रयत्नतो तारयेम दिशनामुहुर्मुहुः तेन भक्तिरसमन्तरात्मदा मुद्वहेम भवदं त्रिचिन्तकाः विस्फुटावयववेदसुन्दरं तत्तुपुःसुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशी मुन्मिषन् मधुरतारतात्मनाम्